श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता षष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः ससंन्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्यासमिति प्राहुः योगं तं विद्धि पाण्डवा न ह्यसंन्यस्तसङ्कल्पो योगी भवति कश्चन ृक्षर्मे योगं कर्मकारणमुच्यते योगारूढस्य शमकारणमुच्यते यदा हिनेन्द्रियार्देशो न कर्मस्वसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्य दोच्यते उद्धरेदात्मनात्मानं नात्मानमवसाधयेद् आत्मैव ह्यात्मनो बन्धु आत्मैव रिपुरात्मनः